नमस् नमस्सर्वेभ्यः अद्य नवदशमीकक्षार्थं सर्वेभ्यः स्वागतम् वेल्कम् यू आल् फ़ार् द नैन्टीन्त् सेशन् आन् आन्लैन् सैन्स्क्रिट् क्लासस् गतकक्षायाः पुनर्स्मरणं वयं कुर्मः अत्र गतकक्ष्यायां वयं दृष्टवन्तः यः सः अनन्तरं या सा तथैव यत् तत् इति उदाहरणं यः मार्गे गच्छति सः मम मित्रम् एवं दृष्टवन्तः अनन्तरं द वन् हु इस् गोयिङ्ग् इन् द रोड् ईस् मै फ्रेण्ड् यः मार्गे गच्छति सः मम मित्रम् अनन्तरं या uh, या पूजां करोति सा मम माता द वन् हू डस् द पूजा ईस् मै मदर् अ तथैव यत् अहं यत् पुस्तकं भवतः समीपे अस्ति तद मम पुस्तकं द बुक द बुक विच् इज विथ यू इज मै बुक यत् भवतः समीपे यत् पुस्तकं भवतः समीपे अस्ति तत् मम पुस्तकं सो एवम् उदाहरणानि वयं दृष्टवन्तः गतकक्षायाम् एषः एव एकः विषयः एव आसीत् अनन्तरम् अभ्यासविषयः इत्यपि आसीत् सामान्यपरिचयविषये परिचयं वयं कृतवन्तः अनन्तरं सुभाषितद्वयं वयं श्रुतवन्तः अनन्तरम् एषः विषयः अभ्यासपुस्तके त्रिसप्ततिः पुटसङ्ख्यायाम् अस्ति इति अपि वयं दृ दृष्टवन्तः अस्तु अद्यतनविषयः अस्ति अस्मि स्मः इति अत्र उदाहरणं दृष्ट्वा वयम् अवगच्छामः अहं छात्रः अस्मि ऐ एम् ए स्टुडेण्ट् ऐयम् अयं स्टुडेण्ट् अण्ड् तथैव अहं नर्तकी अस्मि ऐ एम् द डेन्सर् इफ़् ए फ़िमेल् सेस् एण्ड् अहं गृहे अस्मि ऐ एम् अट् ओम् अत्र अस्मि इत्यस्य प्रयोगः सामान्यतया इट मीन्स आई एग्जिस्ट आर आई एम देयर सो अहम छात्रः अस्मि आई एम आई एम देयर एज़ अ स्टूडेंट एंड अहम नर्तकी अस्मि आई एम आई एम ए डांसर अहम गृहे अस्मि आई एम एट होम सो बेसिकली इन इंग्लिश यू कैन से आई एम राइट ए एम आई एम सो अस्मि इज इक्वल टू ऑलमोस्ट एम अण्ड् तथैव बहुवचनरूपं वयं छात्राः स्मः वि आर् आल् स्टूडेण्ट्स् अण्ड् वयं नर्तक्यः स्मः वि आर् आल् डेन्सर्स् अण्ड् क्षम्यताम् अत्र दोषः अस्ति वयं गृहे स्मः वि आर् आल् अट् ओम् सो अस्मि मीन्स् ऐ एम् अण्ड् स्मः मीन्स् वि आर् सो दीस् ओन्लि Uh, two sentences, I think it is missed in the Abhyasa Pustaka. I'm not sure. Uh, so that's all for this topic. Uh, if you have any questions, you can ask. And let us also practice this uh, few sentences using these two sentences using these two words. <speaking in Hebrew> बालिका अस्ति सा अस्ति माता अस्ति देवः अस्ति पुस्तकम् अस्ति द्वारम् अस्ति अत्र अहं यदा भवति अहम् अस्मि इति भवति सो वेन् एवर् वि यूस् अहं वि हाव् टु यूस् अस्मि अग्रिमविषयः अस्ति कृते इति सो अत्र उदाहरणं दृष्ट्वा वयम् अवगच्छामः अहं भिक्षुकस्य कृते धनं ददामि अहं धनं ददामि गिव मनी मणि अवेल्त् अहं भिक्षुकस्य कृते धनं ददामि ऐ गिव् मणि टु द बेगर स भिक्षुकस्य कृते द बेगर अन् अग्रिम उदाहरणम् अहं क्षम्यतां शिक्षकः छात्रस्य कृते विद्यां ददाति The teacher gives vidya to the uh, student. Atra chatrasya krite means to student. And tathaiwa aham tasya krite pustakam dadami. Aham pustakam dadami. I am giving the book. Aham tasya krite pustakam dadami. I give book to him. And tathaiwa balikayaha krite kandukam dadami. Kandukam dadami. I give book. अण्ड् बालिकायाः कृते कन्दुकं ददामि ऐ गिव् बाल् टु द गर्ल् अन् तथैव बालकस्य कृते मधुरं माता ददाति माता मधुरं ददाति मदर् गिव्स् स्वीट् बालकस्य कृते मधुरं माता ददाति द मदर् गिव्स् स्वीट् टु द बाय् अण्ड् देवः भक्तस्य कृते ज्ञानं ददाति देवः ज्ञानं ददाति देव् गाड् गिव्स् द नालेज् देवः भक्तस्य कृते ज्ञानं ददाति गाड् गिव्स् नालेज् टु द डिवोटि स अत्र कृते यत्र आगच्छति तस्य सामान्य अर्थः तु इति आङ्ग्लभाषया वक्तुं शक्नुमः उदाहरणं भिक्षुकस्य कृते टु द बेग्गर् छात्रस्य कृते टु द स्टुडेण्ट् तस्य कृते टु हिम् एंड बाया कते टू गर्ल अंड बा टू बाय अंडे टू डिवटी सामते यमत पोसीसिव ष्टि विभक्तिपम पोसेसिव आंग्ल भाषा वादा सो सामत षि विभक्तिपम तेरवर्ूज कृते सो देर वी यूज पोसीसिवर्म्स आउन्स् भिशुक देश से देवाल वाटिकया महिलायाट्या कूप्या मगस ने सो लाइक दट आलवेज विल यूल यूजी फॉर्म्स अलांग कृते सो विन वी यूज कृते इट द मीनिंग ऑफ टू आर् फॉर द सेक आफ् भिक्षुका सो दट इज वाट् इट द मीनिंग सो लेटस् ट्रै टु फ़्रेम् फू सेण्टेन्सेस् यूसिङ्ग् कृते अत्र अग्रिमविषयः अस्ति अभवत् इति अत्र सामान्यतया समाप्तम् इति वयं समाप्तम् पदस्य अर्थं वयं जानीमः तथैव अभवत् इत्यस्य पदस्य अर्थः अपि भवति सामान्यतया परन्तु कश्चित् भेदः दृश्यते अभवत् समाप्तम् इत्यस्य इदानीं वयं पशा परीक्षा अभवत एक्सा वास् ओवर् अंड पाठ अभवत देसेंस्र् ओवर् अंड भोजनम अभवत फूड हीटिंग द लंच लंच आर्ुड इजवर् अंड अल्प आहार अभवत मिनी मील ब्रेकफास्ट इज ओवर एंड कार्यक्रम अभवत द फ़ङ्क्षन् आ द इवेण्ट् वास् ओवर् एण्ड् क्रीडा अभवत् दे गेम् वास् ओवर् अण्ड् योगाभ्यासः अभवत् द यो प्राक्टीस् आफ़् योगा वास् ओवर् अत्र सामान्यतया अभवत् इत्यस्य प्रयोगः यत्र समाप्तम् इति भव वयं वदामः तस्मिन् स्थाने अभवत् इति वक्तुं शक्नुमः अत्र अभवत् इत्यस्य रूपस्य परिवर्तनं लिङ्गम् अनुसृत्य పరివర్తనం నా భవతి ఉదాహరణ పరీక్షా అభవత్ అపి అభవత్ భోజనం అభవత్ పరంటు సమాప్తం ఇత్య ప్రయోగే పరీక్షా సమాప్త పట సమాప్ భోజనం సమాప్తం ఏం భవతి సో హి అభవత్ ఇట్ విల్ నాట్ చేంజ్ అకార్డింగ్ టు ద జెండర్ బట్ సమాప్తం దట్ విల్ చేంజ్ అకార్డింగ్ టు ద జెండర్ లైక్ సమాప్త సమాప్త సమాప్తం ఇన్ మెస్క్లిన్ ఫెమినిన్ అండ్ న్యూటర్

Samapta means the examination, the process of the examination has reached the end. That is the meaning. And Pariksha Habavat, Pariksha was over, it means it has reached the end very long back. It is little far away from the current present. So that is a little bit of difference you can feel. Like pataha, uh, Bhojanam Samapta means the Bhojanam, the eating process has reached its end. And Alpaharaha Samaptaha, the breakfast has reached its end. And Krida Samapta, the game has reached its end. And Krida Abhavat. Krida as the game is over. And Karekramaha Abhavat, the event is over. That means it has reached the end long back, little long back. So that is the little difference you can feel between the Samaptam and Abhavat. अत्र अग्रिमविषयः इव अत्र इव इति आङ्ग्लभाषया लैक् अथवा एस् इति वक्तुं शक्नुमः उदाहरणं गायकः इव बालकः गायति बालकः गायति द बाय् सिङ्ग्स् गायकः इव बालकः गायति द बाय् सिङ्ग्स् लैक् ए सिङ्गर् सो बेसिक्लि वि आर् कम्पेरिङ्ग् ए सिङ्गर् वित् ए बाय् అన్ తథవ మధురం ఇవ కృతే పుస్తకం రోచతే అత్ర దోష అస్ సో పుస్తకం రోచతే ద బాయ్ లైక్స్ ద బుక్ మధురం ఇవ పుస్తకం రోచతే ద బాయ్ లైక్స్ ద బుక్ లైక్ ఎ స్వీట్ అత్ర అక్క బాలి దోషం బాళకాయ ఇది మధురం బా మధురం ఇవ బాలకాయ పుస్తకం రోచతే द बॉय लाइक्स दुक् स्वीट अन् तथा निद्रा कृतवान्व अभिन कौतीकन कवक दाय ऐक्स निद्रा कृतवान्सिफ्ई स्लिपट् एसिफ स्लेपट्ड ई वास्टिंग ऐसीप्टट् सो निद्रा कृतवान्व अभिन कौतीक तथा मम माता इव अहं न पचामि ऐ डोण्ट् कुक् लैक् मै मदर् अत्र एते अत्र पश्यन्ति चेत् इव इति सामान्यतया लैक् इति आङ्ग्लभाषया वक्तुं शक्यते लैक् गायकः इव बालकः गायति मधुरम् इव बालकाय पुस्तकं रोचते निद्रां कृतवान् इव अभिनयं करोति बालकः मम माता इव अहं न पचामि So in all these cases, iva means like, and wherever you want to compare uh, even two events, you can use this. Kali saha iva anyaha kopi kavitam So we can use iva in those uh, cases. So if you have any questions, let us clarify and let's also try practicing few sentences using iva.

कति देवालयाः सन्ति कति उत्पीठिकाः सन्ति एवं तस्य प्रयोगः बहुवचने भवन्ति तस्य उत्तरं सामान्यतया कति बालकाः सन्ति पञ्चबालकाः षट् बालकाः सन्ति एवं भवति कति पाण्डवाः सन्ति पञ्चपाण्डवाः सन्ति कति गृहाणि सन्ति दशगृहाणि सन्ति एवं तस्य उत्तरमपि भवन्ति इदानीं कियत् प्रकाशः अस्ति तथैव अस्ति, कियु अस्ति सुंदर बालकाः अलका वह गणयुँमें शक्नुमः वी कैन काउंट द नंबर बॉयज अतः कति इति वक्तुं शक्नुमः सो वी कैन यूज कति एवर वी कैन तथैव प्रकाशः अस्ति द एवर इट इज दैट वी कैन नॉट काउंट सो इन दैट केस वी टू यूज कियत कियत प्रकाश कियत वायु और दौ मच ऐर दीय सुंदर अस्ट हौ ब्यूटिफुल इट इज एंड तथे कियत जलमस्त मच वाटर इज कियत भक्ति अस्ति हौ मच डिवोशन इज लाइक दट वेरवर् वी आर नॉट एबल टू कौंट वी आर जस्ट टाकिंग अबउट द क्वांटिटी In those places, we can use kiet. Atra kopi prashna stichet, prashtum shaknuanti. Tateva vakya bhyaasam api vayam kurumaha. So, mostly the kiet will be used for all the adjective forms. Unnataha, stolaha, Krishah, lagu, bahu. So, for all these kind of adjective forms, we can use kiet. Kiet maduram, kiyat, sundaram, kiyat. उन्नतः अस्ति कियत् वामनम् अस्ति कियत् स्थूलः अस्ति कियत् र कृशः अस्ति सो फ़ार् आल् अब्जेक्टिव् फ़ार्म्स् यु केन् यूस् कियत् अण्ड् कियत् वेगं कियत् okay. दूरम् अस्तु अद्य uh, एतावन्तः विषयाः एव सन्ति अद्यतन uh, कक्षायाः सङ्क्षेपः अस्ति अत्र अस्मि स्मः अहं छात्राः अस्मि अहं नर्तकी अस्मि इति दृष्टवन्तः तथैव वयं छात्राः स्मः वयं भारतीयाः स्मः एवमपि वक्तुं शक्नुमः अनन्तरं कृते इति यत्र दान दानक्रिया भवति तत्र कृते इति प्रयोगः भवति अहं भिक्षुकस्य कृते धनं ददामि बालकस्य कृते कन्दुकं ददामि अहं तस्य कृते पुस्तकं ददामि एतानि प्रयो एते प्रयोगाः भवन्ति अनन्तरं अभवत् इत्यपि वयं दृष्टवन्तः भोजनम् अभवत् कार्यक्रमः अभवत् अल्पाहारः अभवत् इति अनन्तरम् इव इति आङ्ग्लभाषया लैक् इति वक्तुं शक्नुमः अ... गायकः इव बालकः गायति अ... निद्रां कृतवान् इव बालकः अभिनयं करोति एवम् उदाहरणानि वयं दृष्टवन्तः अनन्तरं कति कियत् एतयोः भेदः अपि भेदमपि वयं दृष्टवन्तः यथा कति बालकाः सन्ति कियत् प्रकाशः अस्ति कति नर्तक्याः सन्ति कियत् जलम् अस्ति एवं वयं दृष्टवन्तः अनन्तरम् एते विषयाः सर्वे अपि अस्माकम् अभ्यासपुस्तके न सन्ति सो वट् अवर् टापिक्स् गिवन् इन् द लिस्ट् इयर् दे आर् नाट् प्रसेण्ट् इन् द अभ्यासपुस्तकं सो दीस् आर् द कैण्ड् आफ़् अडिश्नल् टापिक्स् बट् ऐ फील् इट् इस् इम्पार्टेण्ट् फ़ार् ए कान्वर्सिङ्ग् तथैव इतः परं ये विषयान् यान् विषयान् वयं चर्चां कुर्मः ते विषयाः सर्वे अपि अभ्यासपुस्तके न भवति न भवन्ति सो वाट् अवर् टापिक्स् विच् वि डिस्कस् आर् विच् विल् डिस्कस् इन् फ़्यूचर् फ़्रम् नौ आन् सो दे विल् नाट् बि प्रसेण्ट् इन् द अभ्यासपुस्तक सो दट्स् वाट् फ़ार् टुडेस् सेशन् अस्तु धन्यवादः वयम् अग्रिमकक्षायां वयं सर्वे Amelisha Maha. Thanks for attending this session. Let us all meet in the next session. Thank you.